विषयः तन्त्रयुक्तयः अनुसन्धानं च इति। तत्र अधुना सर्वत्र विश्रुतं विख्यातं सर्वत्र चर्च्यमानं IKS इति पदम् अस्ति। तो एषा कार्यशाला अपि IKS विषये एव अस्ति, भारतीय ज्ञानपरम्परा इत्येव। तत्रापि वयं जानीमः तत्र AICTE प्रभृति IIT संस्थाः अपि नैकाः तत्र विशेषेण तत्र IKS विषये दत्तावधानाः सन्ति। To promote interdisciplinary research on all aspects of Indian knowledge, preserve and disseminate Indian knowledge systems for further research and societal applications इति। एवं सर्वत्रापि सेंटर्स फॉर एक्सलेंस IIT मध्ये विशेषेण तत्र भारतीय ज्ञानपरम्परायाः विषये तत्र आदरः वर्धमानः अस्ति। तत्रापि विशिष्य यदा वयं पश्यामः अप्लिकेशन विषये बहु चिंता अस्ति, कंटेंट विषये बहु चिंता अस्ति। तो किं किं तत् शास्त्रम् एतत् शास्त्रं वैद्यकीयं शास्त्रं सिविल इंजीनियरिंग आर्किटेक्चर सो ऑन एंड सो फोर्थ तत्र कंटेंट विषये महद् अवधानम् अस्ति, अवश्यमेव भवेत्। परन्तु यत् कंटेंट अस्ति IKS मध्ये तत् कंटेंट यत् निर्मितं यद् वस्तु अस्ति तत् निर्मितं मेथडोलॉजी विना नास्ति। अधुना एव निदेशकवर्याणां वचनमपि आसीत्, विधिः कः, व्हाट इज द मेथडोलॉजी इति विषये स्पष्टता नास्ति इति तैः उक्तं। नाम तत्र आविष्काराः सन्ति परन्तु बहुधा केन विधिना स च आविष्कारः सम्पन्नः इति विषये स्पष्टता नास्ति इति। वस्तुतः अत्यन्तं समीचीनः विषयः सः। IKS मध्ये यथा तत्र आविष्काराणां विषये विद्यमान प्राचीन आविष्काराणाम् अधुनातन एप्लिकेशन् प्रयोग विषये यथा चर्चा भवेत्, कथं सः आविष्कारः अभूत् इति तत्र विधानस्य विषये अपि मेथडोलॉजी विषये अपि चिन्तनीयं भवेत्। पाश्चात्य विधानेन IKS ज्ञानस्य परिशीलनं मिस्मैच भवति, इनकम्पैटिबल भवति। तर्हि प्रश्नः भवति तर्हि मेथडोलॉजी इति किमपि आसीद् वा इति एकः प्रश्नः अपि। कश्चन ऋषिः वृक्षस्य अधः उपविष्टः, साक्षात् उपरिष्टात् तस्य ज्ञानं डाउनलोड अभवत् वा? आकाशात् पतितं तोयम् इतिवत् आकाशात् ज्ञानं पतितं वा तस्य शिरसि, येन सः विषयं प्रपञ्चितवान् सः ऋषिः? तथा न स्यात्, नास्त्यपि। वस्तुतः सर्वेपि परिश्रमं कृतवन्तः, व्यवस्थितविधानेन परिश्रमं विधाय एव ज्ञानं निर्मितवन्तः। ज्ञानस्य the architecture of knowledge was meticulously built by systematic methodological work इत्यत्र सन्देहः नास्ति। मेथडोलॉजी तर्हि बहुधा उक्तं, तर्हि यतो अन्यदपि मेथडोलॉजी साक्षात् न दृश्येत, परन्तु 18 विद्यास्थानानि, प्रतिविद्यास्थानं नैके ग्रन्थाः, अनेके विषयाः, नाम यत् मैथमेटिकल मॉडल यद् अष्टाध्याय्याम् अस्ति इति उक्तम्, एवं तादृशाः अनेके विषयाः सन्ति। तत्र क्वालिटी क्वांटम उभयमपि बहु अधिकमस्ति भारतीय ज्ञानपरम्परायाः विषये। तर्हि तादृश क्वालिटी कंटेंट एंड द क्वांटम ऑफ आउटपुट that presupposes a well oiled, a very systematic methodology इति एव अस्माभिः ऊहः। अनुमानेनापि अवश्यं मेथडोलॉजी अस्ति इत्येव अस्माभिः गम्यते। तर्हि तत्र मेथडोलॉजी किम् इति प्रश्नः इदानीन्तनः न, बहुकालात् पूर्वमेव प्रोफेसर वामन केशव लेले इति महोदयः स्वस्य ग्रन्थे प्रश्नं कृतवान्। Had the ancient Indians conceived a form of scientific composition, had they developed a method of treatment
of scientific subject in an orderly manner? Did they expound all aspects of a given subject, or they confined their discussion to a few of them only? Did they reproduce the views of the past or the contemporary thinkers? Was there a mode of cross references? What style did they resort to establish their new thought and theories? Did the idea of rendering the subject matter intelligible as well as enjoyable ever strike them? Had the ancient Indian intellectuals devised any methodology of writing scientific works? इति एषः एव अतिप्रश्नः इति उच्यते. प्रश्नोपनिषदि आश्वलायनः प्रश्नं पृच्छति, कुत एष प्राणो जायते, कथमायात्यस्मिन् शरीरे, आत्मानं वा प्रविभज्य कथं प्रातिष्ठते, केनोत्क्रमते, कथं बाह्यमभिधत्ते इत्येवं प्रश्नानाम् आवलिमेव करोति. तदा पिप्पलादः महर्षिः गुरुः उत्तरं वदति, अतिप्रश्नान् पृच्छसि ब्रह्मिष्ठोऽसि तस्मात् ते अहं ब्रवीमि इति. एवं प्रश्नसरणिः एव यदा क्रियते, सामान्यतः सामान्याः अध्यापकाः कुपिताः भवन्ति. एकं प्रश्नं पृच्छतु, एककालावच्छेदेन एकमेव प्रश्नं पृच्छतु. एवं प्रश्नसरणिं कृत्वा शिरोवेदनां न उत्पादयतु इति सामान्य अध्यापकाः वदन्ति. परन्तु प्रश्नोपनिषदि, उपनिषदः एव नाम किं? प्रश्नोपनिषदि. अतः प्रश्नानां प्रोत्साहनम् आसीत्. तया एव शैल्या अयमपि वामनकेशव लले महोदयः प्रश्नानाम् आवलिमेव कृतवान्. कस्मिन् विषये प्रश्न? प्राणविषये प्रश्नः वा मेथडालजी विषये प्रश्नः? विधिः, सो साइंटिफिक राइटिंग, सिस्टमैटिक राइटिंग इत्यस्य विषये व्हाट इज द मेथडालजी, the theoretico scientific methodology of ancient treatises, tantra yuktihi इति अस्य पुस्तकस्य 1981 मध्ये प्रथमं प्रकाशनम् अभूत् चौकम्बा परतः. तस्मिन् पुस्तके आदौ एव एते प्रश्नाः कृताः सन्ति लले महोदयेन. अत्र वयं पश्यामः चेत् प्रश्नानां स्वरूपं किञ्चित् अवलोकयामः चेत् अत्र शोध कंटेंट विषये प्रश्नः अस्ति. ओरिजिनल कंटेंट अस्ति वा इति कंटेंट विषये प्रश्नः अस्ति. किञ्चित् विमर्शं कुर्मः, चिन्तयामः चेत् एतत् स्लैड् सर्वं भवद्भ्यः लभ्यते, तत्र भवन्तः एव परामर्शं कुर्वन्तु. कंटेंट, स्ट्रक्चर, लैंग्वेज इति एतेषां भाषा विषये अपि अस्ति. डिड द आइडिया ऑफ रेंडरिंग द सब्जेक्ट मैटर इंटेलिजिबल एज वेल एज एंजॉयबल, भाषा अपि कथं भवेत्, तत् पुस्तकं पश्यामि चेदेव इतः परं तन्न स्पष्टव्यम् इति भावना न भवेत्. कठिनः विषयः चेदपि, यथा शंकराचार्याणां भाष्य विषये वाचस्पति मिश्राः कथयन्ति, भाष्यं प्रसन्न गंभीरं तत् प्रणीतं विभज्यते इति भामत्याम् आदौ ते कथयन्ति. प्रसन्नमपि भवेत् परन्तु गंभीरमपि भवेत्. तादृश भाषा शैली आसीद् वा इति अपि. अतः कंट लैंग्वेज विषये अपि रिसर्च केवलं न, रिसर्च भाषा अपि कथं भवेत्. इज देयर अ बैलेंस बिटवीन इंटेलिजिबिलिटी एंड आल्सो डेप्थ. सो एवं बहु चिन्तितम् अस्ति. एतादृश प्रश्नः कृतः अस्ति, तस्य उत्तरं किम् इति चेत् एकम् उत्तरं भवितुमर्हति. वयम् अस्माकं शास्त्राणि पश्यामः चेत् बहुभ्यः मूलेभ्यः बहूनि दर्शनानि सन्ति, बहुविध ज्ञानस्रोतांसि सन्ति. तत्र कंटेंट, स्ट्रक्चर, लैंग्वेज इत्यादि विषये कथं विनूतनं किञ्चित् ज्ञानम् आविष्कर्तव्यम् इति विषये, स्ट्रक्चरिंग कथं तस्य व्यवस्थापनं, तत्रत्य भाषा कथं भवेदिति साहित्ये, अस्माकं शास्त्रीय साहित्ये नैकानि उदाहरणानि लभ्यन्ते. सर्वत्र सर्वस्यापि चिन्तनमेव आदौ चिन्तनं, थॉट तः थीसिस् पर्यन्तं. थॉट खलु आरंभ बिंदुः. कश्चन वृक्षस्य अधः आसीत्, तस्य शिरसि किं पतितं? सेवफलं पतितं. तत् एकं थॉट. किमर्थं तत् अधः पतति, किमर्थं तत् न उपरि गच्छति इति एकं थॉट आरब्धं. ततः सः ग्राविटी इति थीसिस् पर्यन्तं नीतवान् न्यूटन्. अतः थॉट इत्यतः आरम्भः तत् थीसिस् पर्यन्तं नेतुं शक्यते. तद्विषये अस्माकं दर्शनेषु नाना स्रोतोभ्यः
अस्माकं सूचनाः लभ्यन्ते। योगसूत्रेषु कतिविधं चिन्तनं भवितुमर्हति। पञ्चवृत्तयः इति उच्यन्ते। पञ्चवृत्तीः जानन्ति वा भवन्तः? काः पञ्चवृत्तयः? प्रमाण, विपर्यय, विकल्प, निद्रा, स्मृतयः। प्रमाण प्रमेय विकल्प निद्रा स्मृतयः प्रमाणाः पञ्चवृत्तयः। चर्चा आसीत् रामनाथन् महोदयस्य। भवन्तः निद्रावशं गताः इति कदाचित् वदन् आसीत्। भवद्भिः सम्यक् वक्तुं शक्यते। योगशास्त्र आधारेण निद्रापि चित्तस्य किञ्चन कार्यमेव। वृत्तिः नाम कार्यं। तर्हि चित्तस्य कार्यमेव अहं कुर्वन् आसम्, अहं कुर्वती आसम् इति सधैर्यं भवद्भिः वक्तुं शक्यते। विषयान्तरं भवतु। अतः प्रामाणिकं ज्ञानम्, अप्रामाणिकं ज्ञानं, कल्पना इत्येतत् सर्वमपि चिन्तनस्य विषये एव बहु चिन्तनं कृतमस्ति। वाट् इस् अ थाट्, हौ मेनि टैप्स् आफ् थाट्स्, वाट् आर् आल् द इन्फ्लुयेन्सस् आन् थाट् इति विषये ततः एव खलु थीसिस् इत्यस्य आरम्भः, कण्टेण्ट्। तर्हि तद्विषये योगशास्त्रम् अस्माभिः प्रवेष्टव्यं। तर्हि एकं चिन्तनम् आगच्छति, तदुपरि प्रश्नोत्तरं भवति। प्रश्नः कः, उत्तरं किं, तद्विषयेपि नाना पदानि अपि सन्ति। प्रश्नः, पृच्छा, जिज्ञासा, एकैकस्यापि निर्वचनमस्ति। प्रश्नो नाम कः, नाम पृच्छा नाम का, जिज्ञासा इत्यस्यापि निर्वचनमस्ति। तत्सर्वम् इदानीं न प्रस्तौमि, परन्तु गदाधरी, न्यायसिद्धान्त मञ्जरी इत्यत्र सर्वत्रापि एतेषां पदानामेव निर्वचनमस्ति। वाट् इस् द डेफिनेशन् आफ् अ क्वश्चन् इत्यादि। उत्तरस्यापि लक्षणं, हौ एन् आन्सर् हेस् टु बि गिवन्। पक्षस्य व्यापकं सारम्, असन्दिग्धम् अनाकुलम्, अव्याख्यागम्यम् इत्येतत् उत्तरं तद्विदो विदुः इत्येवं तत्र हौ टु आन्सर् अ क्वश्चन् इति विषये। सो यु हेव् अ थाट्, यु हेव् क्वश्चन्स् अण्ड् आन्सर्स् आन् दट्, and then slowly you define your area of work. तत्र अतिव्याप्तिः, अव्याप्तिः, असम्भवः। न्यायशास्त्रविद् अत्र अरविन्द झा महोदयः अस्ति, एतत् सर्वं जानाति, अत्यन्तं निपुणः तस्मिन् विषये। अतः हाउ टू डेवलप द स्कोप, हाउ टू डिफाइन द स्कोप ऑफ अ वर्क, तत्र तदनन्तरं तदागच्छति। तदनन्तरं न केवलं स्वस्य अनुमानम्, अन्यस्य कृते अपि अहं तत् कथं प्रत्याययामि। प्रतिज्ञा, हेतुः, उदाहरणम्, उपनयः, निगमनम् इति पञ्चावयववाक्येन अहं कथं तत् प्रतिपादयामि, मदीयं चिन्तनम् इति विषये पुनः न्यायशास्त्रमेव प्रवेष्टव्यम्। पुनः तत्र अस्तु प्रतिपादनसमये ग्रन्थस्य अधिकरणानि निर्मातव्यानि, सेक्शन्स् आफ् द ट्रिटैस् निर्मातव्यम्। अधिकरणस्य लक्षणमपि शास्त्रेषु प्रसिद्धम्, विषयो विषयश्चैव इत्यादि। तत्र अहं न प्रविशामि, परन्तु सूचयामि यत् हिण्ट्स् अस्ति। विस्तृत शास्त्र वाङ्मये थाट् टु थीसिस् पर्यन्तं गन्तुं नैक सूचनाः वर्तन्ते। मीमांसाशास्त्रं प्रवेष्टव्यं तदर्थं। चित्तस्य विभागविषये कुत्र अस्ति विचारः? योगशास्त्रे अस्ति। प्रश्नोत्तरस्य विषये अवगन्तव्यं चेत् न्यायशास्त्रं प्रवेष्टव्यम्। अतिव्याप्ति अव्याप्ति विषये पुनः न्यायशास्त्रम्। अधिकरणस्य लक्षणं मीमांसातः। पुनः लेखनस्य पुनः एकं तात्पर्यं, विद्यमानग्रन्थे किं तात्पर्यम् इति अवगन्तुम् उपायाः सन्ति, उपक्रमोपसंहारौ इत्यादि। अथवा तस्य किञ्चित् क्रमं परिवर्तयामः चेत् एकतात्पर्यकतया कथम् एकः ग्रन्थः निर्मातव्यः। तिलकाष्ठ महिषबन्धनम्, एतेषां मध्ये सम्बन्धः अस्ति वा? तेनालीरामस्य कथा अस्ति। तिलकाष्ठ महिषबन्धनम् इति कश्चन पृष्टवान् इति, कः ग्रन्थः भवता अधीतः इति। तिलकाष्ठ महिषबन्धनम् इत्ययं ग्रन्थः मया अधीतः इति श्रोतुं कथमस्ति? बोम्बास्टिक् इति वदामः। महत् किञ्चन पुस्तकं, महान् कश्चन ग्रन्थः इति, परन्तु परस्परम् असम्बद्धम्। तिलकाष्ठ महिषबन्धन इत्यादि तद् न भवेत्। सर्वत्र आरम्भतः अन्तपर्यन्तम् एकः एव विषयः यथा प्रतिपादितः भवेत्, एकतात्पर्यकता यथा भवेत्, तथा कस्यचन ग्रन्थस्य निर्माणं कथम्। उपक्रमोपसंहारौ, अभ्यासः, अपूर्वता, फलम्, अर्थवादः, उपपत्तिः इत्येवं क्रमः अस्ति वेदान्ते, मीमांसायां। तदस्माभिः द्रष्टुं शक्यते। तत्र सम्प्रदाये अपि अस्य बहु प्रसिद्धिः अस्ति। लेखनस्य भाषा कथं भवेत् इति विषये अपि सम्प्रदाये, शास्त्रसम्प्रदाये बहवः उल्लेखाः सन्ति। सूत्रवत्
कथं ग्रन्थस्य लेखनं करणीयं। सूत्रस्य लक्षणं किम्? अल्पाक्षरम्, असन्दिग्धं, सारवद्विश्वतो मुखम् इत्यादि वयं जानीमः। तस्य लक्षणं न जानीमः इति न, परन्तु have we seen it with an eye of it being a research methodology? रिसर्च भाषा कथं भवेत्? पाणिनि महर्षिः सूत्राणि प्रणिनाय, पतञ्जलि महर्षिः सूत्राणि प्रणिनाय, न्यायशास्त्रकारः सूत्राणि लिलेख, परन्तु तस्य भाषा कीदृशी? So the definition of sutra is not just the definition of sutra. It is an indicator for us as to how our language should be. मया केवलं सूत्रस्य लक्षणं द्रष्टव्यम् इति न, मयापि किं कर्तुं शक्यते? सूत्रवत् ग्रन्थप्रणयनं कर्तुं शक्यते। तदर्थमेव लक्षणं दत्तमस्ति। भवद्भिः अपि प्रयत्नः कर्तुं शक्यते। So it is an indication of language, how the language should be. So language methodology. इदानीं सामान्यतः रिसर्च पेपर भवन्तः लिखन्ति। रिसर्च पेपर आरम्भे किं भवेत्? abstract इति उच्यते। इदमेव सूत्रलक्षणं। किमर्थम्? abstract इत्यस्य स्वरूप वर्णनकर्तृ किमर्थं न भवेत्? Why can't these be the parameters for an abstract? तद् वयं न चिन्तयामः। वयं केवलं तत् सूत्रलक्षणम् इति कृत्वा we will bracket it and keep it away. Then will we apply it as a definition for an abstract? अतः तथा यदि वयं तत् चिन्तयामः, it's a direct application in our research. एवमेव भाष्यस्यापि लक्षणमस्ति। तस्य वयं लक्षणं पश्यामः। सूत्रस्थं पदमादाय पदैः सूत्रानुकारिभिः स्वपदानि च वर्ण्यन्ते। भाष्यं भाष्य टू टायर राइटिंग ऑफ द लैंग्वेज। सूत्रस्य यत् पदं तस्य आधारेण विवरणं करणीयं, स्वस्यापि व्याख्यानस्य पुनः विवरणं करणीयम्। Only if I do a two-tier interpretation, then my commentary will be complete. So in my writing, am I ensuring that I do a two-tier interpretation? इत्यपि चिन्तयितुं शक्यते। अहं सूत्रकारस्य विवरणं करोमि चेत् अलम् इति न। भवता सूत्रकारस्य यद् विवरणं कृतं, have you made it intelligible? Have you revisited your interpretation and have you again rewritten and reparaphrased and have written it in a second tier? तदपि चिन्तयितुं शक्यते। अतः भाषाशैली वार्तिकविषये तु भवन्तः जानन्त्येव, उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते इति। तदपि भाषाशैली विषये एव। अतः be it the content, structure, language इति विषये खलु लेले महोदयस्य प्रश्नः आसीत्। Was there a methodology for research content, research structure, research language इति प्रश्नः आसीत्। प्रश्नस्य उत्तरम् आम् वा न वा? लेले महोदयस्य या प्रश्नावलिः आसीत् तस्य उत्तरम् आम् वा न वा? भारतीय ज्ञान परम्परायां तेषां प्रश्नानाम् उत्तरम् अस्ति उत न? आम् इति वक्तव्यं भोजनवेला, तदा एव ज्ञायते। आम्, परन्तु एकः प्रश्नः। एतत् सर्वं ज्ञातुं मया मीमांसाशास्त्रमपि प्रवेष्टव्यं, योगशास्त्रमपि प्रवेष्टव्यं, सम्प्रदायतः अपि विषयाः गृहीतव्याः इत्येवं नानामूलतः मया विषयः सङ्गृहीतव्यः इति यदा इस् देर् वन् स्टाप् शाप्, सर्वमपि एकत्र, प्रायः सर्वमपि रिसर्च कंटेंट विषये, स्ट्रक्चर विषये, लैंग्वेज विषये मार्गदर्शनम् एकत्र लभ्यते वा? सर्वदापि गौण एतत् लाघवं गौरवम् इति पश्यन्ति शास्त्रे। शास्त्रे लाघवमार्गः गौरवमार्गः इति भवति। प्राणायामः एवमपि कर्तुं शक्यते। कदाचित् केचन किं कुर्वन्ति, एवमपि प्राणायामं कुर्वन्ति, द्राविड प्राणायामः इति कदाचित् शास्त्रे परिहासः क्रियते। तर्हि कथं प्राणायामकरणेन सौकर्यं भवति? एवं करणेन सौकर्यम्। एकत्र एतेषां सर्वेषाम् उपलब्धिः अस्ति वा? भिन्नानि शास्त्राणि अस्माभिः प्रवेष्टव्यानि वा इति प्रश्ने सति एकत्र अस्ति इति चेत् लाघवं, प्रायः सर्वम् अस्ति इति चेत् लाघवं। तर्हि लाघवोन्मुखाः वयं, तर्हि one place where can we
find guidance, instructions on content structure language of a research thesis construction. Tadapi IKS Moolatah, Bharatiya Prachina Jnana Paramparatah. In one place do we find such references? Iti yadi uchyate, tarihi tasya uttarameva kim bhavati? Mama vyakhyanasya vishayah bhavati tantra yuktihi. Tantra yuktayah. Mama vyakhyan vishaya sparshartham etavati peethika arachaniya. Parantu this peethika is not out of place, but to bring in the focus, I had to tell all these aspects. So, if you want in one place, most of these aspects, guidance on content, structure and language, tarhi bhavadbihi tantra yukti vishaye chintaniyam. Kim aham vadami etad vishaye tantra yuktayah eva solution for all these question iti chetanna. Bahavaha. There is almost a century of scholars who are aware of this potential of tantra yuktis. Tantra yukti shabdasya kaha artha ityadi agre pashyamaha. Parantu the potential of tantra yukti vishaye, since the beginning of the 20th century till now, many scholars are aware of the potential. The point is, the potential of IKS, not only on tantra yukti, the potential of IKS was very well known since a long time, but we have not exploited the potential of IKS. Only now, since a decade, we are slowly opening up and trying to explore the potential of Tantra Yukti and all the aspects of IKS. Now, with regard to the Tantra Yukti Vishay, you can see I have chronologically arranged the views of scholars. So scholars were aware of the potential of Tantra Yukti since the beginning of 20th century. Tama Shastri, who was the one who translated Kautilya Arthashastra into English for the first time from Mysore, he says Tatra Yuktis are plan of a treatise. How to plan a treatise? Satish Chandra Vidyabhushana, who wrote a primer on Indian logic, very wonderful work. So he says Tantra Yukti is forms of scientific argument. You can see the chronological progression also. And then Gerhard Oberhammer, a German scholar. So he notes formal elements which gave form to a scientific work, Tantra Yukti. And then N.E. Swami, he wrote, or he was in charge of publishing a book called Tantra Yukti Vichara by Neelamegha Bhishak. It's a 9th century work on methodology, which was focused on Ayurveda basically, but still it is an independent research methodology work by Neelamegha Bhishak. So in that, he says what Tantra Yukti is: methodology and technique which enable one to compose and interpret scientific treatises correctly and intelligently. And then Esther Solomon, who wrote on Indian dialectics, she says method of treatment, maxims for interpretation of textual topics, Tantra Yukti. And then Lele himself, whom I quoted earlier, he says methodology of theoretico-scientific treatises in Sanskrit. And then Mittal, Surendranath Mittal, who analyzed Kautilya Arthashastra, he says an expedient in writing of science. K.V. Sharma, another very great scholar who worked on astronomical treatises on astronomy. So he says methodology in Sanskrit texts on science, that is Tantra Yukti. So you can see right from 1909 till 2006, more than almost a century of scholars are aware of the potential, but it never entered into, it was known as a methodology in scientific treatises, theoretical treatises, but it never entered into the mainstream of research methodology. It was never taught. It is not only more than a millennia of work was guided by Tantra Yuktis, and a century of scholars were aware of the potential, but the mind to apply it into the education system never occurred to anyone, because probably there was a blockage in the mind that, oh, anything that we import from the West only is a methodology. We ourselves cannot have a methodology. That probably there was a block, or that scenario of education also did not permit it that way. So, though
millennia of literature was created by Tantra Yukti. Century of scholars were aware of Tantra Yuktis and its potential, but only by a decade's time, slowly now we can see Tantra Yuktis being part of the research methodology syllabus in many of the universities, especially Central Sanskrit University. So hence, that is the current status about the Tantra Yuktis. And then when we go into the word Tantra Yukti itself, again, when you hear about the word Tantra Yukti, you have to suspend your general understanding of the word Tantra and Yukti. So Panchatantra and so on and so forth, or neither does it mean the Tantra Shastra. So Tantra is to be understood as a systematic discipline of knowledge. Tanoti vipulan arthan tattvamantra samanvitan tranancha kurute yasmat tantramitya bhidhiyate. Yasmin kshetre अथवा यस्मिन् ग्रन्थे विपुलाः अर्थाः सन्ति, नैके विषयाः सन्ति, तत्र तत्त्वमस्ति, तत्त्वं नाम फिलासफी, सत्यविचारः अस्ति, मन्त्रः अपि अस्ति, कौन्सिलिङ्ग् अपि अस्ति, एंड यस्य अनुष्ठानेन त्राणमपि भवति, रक्षणमपि भवति, तत् तन्त्रमित्यभिधीयते. You study normally any discipline, any textbook, to that all this definitions apply. A book on engineering, iti chintayantu. It has so many chapters, a lot of content. Tanoti vipulan arthan. Tattva mantra samanvitan. It speaks about the philosophy and it also gives procedures, mantra, tranancha. If you use those techniques, you are protected. You are protected from laborious work and your work is facilitated easily. So hence, any systematic treatise is called as Tantra, or any field of, especially in this context, it is any systematic treatise that is a Tantra. And then there is another reference also. It says that Tatra Ayurvedaha, Shakha, Vidya, Sutram, Jnanam, Lakshanam, Tantram, Ityanarthantaram. So, Tantram and Shastram are synonymous. So, Tantram is not limited only to Tantra Shastra. So, Tantra is synonymous to Jnanam. Tantra is synonymous to Shastram. So, in the context of Tantra Yukti, so we should be very much aware of the contextual significance of terms. We cannot apply, we cannot say while eating the food, lunchtime is nearing, while eating the food, when I say Saindhavam Anaya, it cannot be a horse. It should only be a salt. Evameva Tantra Yuktinam Sandarbhe Tantram iti padasya Shastram ityarthaha. Iti Tantra Shabdasya Arthaha. Tantra Yukti Ghataki Bhuta Tantra Padasya Arthaha Avalokita. Tatra Yukti Shabdasya tu Arthaha Kaha. Itaretaraabhisambadhasya Artha Samuhasya Upadeshaha. Yuktihi iti. Tata Swayam Nyaya Sutra Bhashye Vatsyayanena Parasparam Sambadhanam Arthanam, a cogent, coherent expression of ideas. Aham Vijnani Bhavami, Vishayan Janami, Parantu Vyavasthita Rupena Vicharan Prakatayami Va. Vyavasthita Kramena Vicharan Prakatayami Va. Tadartham ye upayaha santi tesham upayanam eva atra yukti shabda vachyata. Itaretara abhisambadhasya Itaretara paraspara abhisambadhasya artha samuhasya upadeshaha tadartham yani upakaranani yukti shabda vachyadi yujyante sankalpyante sambadhyante parasparam arthaha prakaranike abhimate arthe virodha vyaghatadi doshajatam apasya anaya yaya virodhaha vyaghataha ityadi doshaha nivaritaha parasparam vyavasthita kramena arthaha pratipadyante तदर्थम यानि उपकरणानि तानि युक्ति शब्द वाच्यानि भवन्ति तंत्रस्य युक्तयः तंत्रयुक्तयः एकस्य शास्त्रस्य यत् ज्ञानं तद् व्यवस्थित रूपेण प्रतिपादयितुं यानि उपकरणानि तानि तंत्रयुक्ति पदवाच्यानि भवन्ति इत्यर्थः. तर्हि अस्य अवश्यमेव ज्ञानं सर्वैः
शास्त्राध्येतृभिः अग्रे शास्त्रनिर्मातृभिः अहं शास्त्रम् अवगन्तुम् इच्छामि, मम कृतेपि अस्य ज्ञानम् आवश्यकम्। यतोहि केन रूपेण अत्र विचाराः परस्परसम्बद्धतया प्रतिपादिताः इति मया अवगन्तव्यम्। मयापि यदा लिख्यते थीसिस् यदा भवन्तः अग्रे लिखन्ति तर्हि मयापि इतरेतरसम्बद्धस्य अर्थसमूहस्य प्रतिपादनमेव भवद्भिरपि करणीयम्। तद्विषये सिद्धमस्ति, सर्वं चिन्तितमस्ति। अतः नूतनतया चिन्तनीयं नास्ति। सिद्धमन्नं परित्यज्य भिक्षामटति दुर्मतिः इति किञ्चित् वाक्यं कदाचित् श्रूयते। अतः मेथडालजी विषये कुत्रापि अन्यत्र न गन्तव्यं। कुत्र आगन्तव्यं? तत्र युक्ति, तत् सिद्धम् अन्नम् अस्ति। तस्मात् अत्र प्रविश्य अत्रत्याः विचाराः एकैकेनापि शोधकर्त्रा अस्य तात्पर्यम् अवगन्तव्यं, कथं विचाराः प्रतिपादनीयाः इति ज्ञातव्यम्। केवलम् एषा काचित् कल्पना आसीत् वा तन्त्रयुक्तिः इति विषये? Was it mere a conceptualization? Was it ever applied? Do we see Tantra Yuktis in an applied form anywhere? Methodology iti vadanti, parantu udaharanam nasti cheta methodology pratipadanam samyak pratignya na kevala hi pratignya प्रतिज्ञातमर्थं साधयेत्। इदं वाक्यं भवद्भिः श्रुतं स्यात्। हाँ, तन्त्रयुक्तिः इति केवलं प्रतिज्ञा कृता अस्ति वा? प्राचीनेषु शास्त्रेषु अस्य उपयोगः, प्रयोगः, विनियोगः अस्ति वा इति चेत् अवश्यमेव। तो यदा शास्त्रे अपि बहुधा तथैव यस्य कस्यचन लक्षणं यदा उच्यते तस्य लक्षणस्य समन्वयः कुत्रचित् दर्शनीयः। लक्षणस्य उदाहरणमपि दर्शनीयम्, अन्यत् किं दर्शनीयम्? प्रत्युदाहरणमपि दर्शनीयम्। इदं लक्षणं कुत्र समन्वेति, कुत्र न समन्वेति खलु? एवम् उदाहरणेन विना, प्रयोगेन विना लक्षणकरणेन प्रयोजनं नास्ति। तर्हि एवमेव तन्त्रयुक्तयः केवलं निर्मिताः इति न, तन्त्रयुक्तीनां विनियोगः अपि कृतः, प्रयोगः अपि कृतः। प्राचीनकालादपि तस्य प्रयोगः, अप्लिकेशन् वास् देर्। तस्य वेरी ओल्ड प्राइमोर्डियल प्रोटोटाइप कुत्र वयं द्रष्टुं शक्नुमः इति चेत्, एंड आइडियल यूटिलाइजेशन कुत्र वयं द्रष्टुं शक्नुमः? कौटिल्य अर्थशास्त्रे वयं द्रष्टुं शक्नुमः तन्त्रयुक्तीनां विषये। कौटिल्य अर्थशास्त्रस्य 15 अधिकरणानि भवन्ति। 15 अधिकरणं तन्त्रयुक्तिः, लास्ट चैप्टर ऑफ कौटिल्य अर्थशास्त्र। भवन्तः पश्यन्ति चेत् तत्र पृथिव्याः लाभपालनोपायः शास्त्रम् अर्थशास्त्रमिति तद् 32 कौटिल्यः आचार्यः वदति, पृथिव्याः लाभपालनार्थं यदिदम् अर्थशास्त्रं मया व्यरचि गतेषु 14 अधिकरणेषु यद्मया रचितं तत् 32 युक्तियुक्ततया मया रचितमस्ति। केवलम् अव्यवस्थितरूपेण मया रचना न कृता, तन्त्रयुक्त्याधारेण मया रचना कृता इति। तत्र भवन्तः पश्यन्ति, so this is a classical application of तन्त्रयुक्तिस्। काः युक्तयः कौटिल्येन आचार्येण प्रयुक्ताः इति आवलिः वर्तते। सो एन्लिस्टिंग अधिकरणं, विधानं, योगः, हेत्वर्थः, पदार्थः, उद्देशः, निर्देशः, अतिदेशः, प्रदेशः इत्येवं युक्तीनाम् आवलिः। सो लिस्टिंग द डिवाइसेस यूटिलाइज्ड। सेकेंड स्टेप इज डिफाइनिंग ईच ऑफ द युक्ति। आदौ अधिकरणम् इत्युक्तम् आवल्याम्, तत्र अधिकरणस्य लक्षणं दत्तमस्ति। यमर्थम् अधिकृत्य उच्यते तदधिकरणम्। यस्य विषये ग्रन्थे प्रतिपादनं क्रियते सब्जेक्ट मैटर इति उच्यते खलु। तो इनिशियली सब्जेक्ट मैटर, सो तत् तस्य निर्वचनं कृतमस्ति। तो युक्तिः काचिदस्ति, युक्तेः निर्वचनमस्ति,
निरुक्तायाः युक्तेः प्रयोगः मम ग्रन्थे कुत्र कृतः तदपि प्रदर्शितमस्ति आदौ एव। सो प्रथम अधिकरणे प्रथम अध्याये आदौ एव तत्र अधिकरणतन्त्रयुक्तेः प्रयोगः मया कृतः इति स्वयं कौटिल्याचार्यः दर्शयति। पृथिव्या लाभे पालने यावन्त्यर्थशास्त्राणि पूर्वाचार्यैः प्रस्थापितानि प्रायशः तानि संहृत्य एकमिदम् अर्थशास्त्रं कृतम्। तर्हि दिस् इस् लैक् अ टाइटल एंड सबटाइटल ऑफ अ थीसिस। तत्र कौटिल्य अर्थशास्त्रं नाम किम्? अर्थशास्त्रम् अर्थशास्त्रम् इति वयं वदामः। अर्थशास्त्रस्य कः अर्थः इति चेत् पृथिव्याः लाभः पालनं। पृथिवी नाम भूमिः, भूमेः लाभः नाम विस्तारः। कश्चित् महाराजः अस्ति, तस्य किं कार्यं? स्वस्य भूखण्डं सः वर्धयेत्। अन्यस्य उपरि आक्रमणं कृत्वा स्वस्य भूखण्डं सः वर्धयेत्। केवलं स्वस्य भूभागं वर्धयति चेत् अलं वा? चेत् तस्य पालनमपि करणीयम्। एकस्मात् पार्श्वात् सः भूभागस्य विस्तारं कुर्वन् गच्छति, अपरस्मिन् पार्श्वे सर्वं नष्टं भवति इति चेत् तेन किं कृतं भवति? अन्ततः आगत्वा किमपि न कृतं भवति। अतः not only acquiring more land for his kingdom but also administering it, एतदेव अर्थशास्त्रम्। पृथिव्याः लाभे पालने च। परन्तु कौटिल्यः वदति इदम् अर्थशास्त्रं मया इदं प्रथमतया क्रियते वा इति चेत् न। यावन्ति अर्थशास्त्राणि पूर्वाचार्यैः प्रस्थापितानि, एतद्विषये अहमेव प्रथमः रचयिता इति नास्ति। पूर्वाचार्याः नैके अर्थशास्त्र ग्रन्थान् रचितवन्तः। तानि संहृत्य प्रायशः तानि संहृत्य एकमिदम् अर्थशास्त्रं कृतम्। So the language is also very scientific. He says probably at the time of the composition of my work, whatever was known to me, I have collected it. See, this is a beautiful example. And you know the period 500 BCE, that's the period of Kautilya. Generally there are various opinions, but even from 3000 years ago, the one who wrote the text, he says probably whatever Arthashastra text was available in my period, I have collected. Where he indicates the limitation of his study also. There may be some which may be missing. So there is a scope of improvement. So how systematic, how well-rounded you can create your title. Yesterday when Ramanathan ji was speaking, there is no need, means someone was speaking about the necessity of a lab to do chemical experiments, etc. The lab can be here itself. So in those days of very minimal instruments, he applied his mind to well-rounded title, subtitle of his thesis he has given, with the limitations also reflected in the title itself. So writing such a subtitle for one's thesis is called as adhikaranam. So yam artham adhikritya uchyate. Tad adhikaranam iti yada vadati. So tesham sarvesham vicharan sangrihya maya vicharaha prastuyate asmin granthe. Nama Shukracharyaha Manuhu Brihaspatihi. Etat sarvam uddritamasti Kautilya Granthe. Barhaspatyaha एवं शुक्र औषनसाः मानवाः इति तेषां सर्वेषां अन्यदपि सः सर्वेषां विचारं केवलं संगृह्य न उक्तवान्, सर्वेषां विचारं संगृह्य अन्ते इति कौटिल्यः इति स्वमतमपि प्रकटयति। यदा शुक्राचार्यस्य ग्रन्थं शुक्रनीतिं पठति, ओ तर्हि अयं वा विचारः, तर्हि मन्त्रिपरिषदि कियन्तः, अग्रिम उदाहरणमपि द्रक्ष्यन्ति भवन्तः, मन्त्रिपरिषदि कियन्तः जनाः भवेयुः? शुक्राचार्यः एकां संख्यां वदति, मनुः अन्यां संख्यां वदति, बृहस्पतेः अनुयायिनः अन्यां संख्यां वदन्ति, जनाः किं भवन्ति? दिग्भ्रान्ताः भवन्ति। तर्हि मन्त्रिपरिषदि कति जनाः भवेयुः?
यथा सामर्थ्यम् इति कौटिल्यः इति कथयति। राज्ञः यत् सामर्थ्यं राज्यस्य च यत् सामर्थ्यं तदनुगुणं मन्त्रिपरिषदः संख्या निर्णेतव्या। देयर इज नो वन साइज दैट फिट्स ऑल इति तस्य विचार वैशिष्ट्यं। तादृश विचाराः सर्वेपि स्वस्य टाइटल मध्ये। अतः we think that writing the title of a thesis is the boring job. No, it should be as comprehensive as possible. By just looking at the title or the subtitle of your thesis, people should be able to appreciate. See, just now we are just looking at these words of Kautilya and appreciating its well-roundedness. केवलं शीर्षकम् उपशीर्षकं च आधारीकृत्य वयं चिन्तयन्तः स्मः, तथा अस्माभिः अस्माकं शीर्षक निर्णय। शीर्षकं कदा दातव्यं? थीसिस् शीर्षकं कदा दातव्यम्? आरम्भे वा अन्ते वा? केचन आरम्भे इति वदन्ति, केचन अन्ते इति वदन्ति। Provisional title in the beginning and the final title at the end. यदा यदा अध्ययनं प्रवर्तते तदा एव इतोपि स्पष्टता भवति. We can start with a provisional title, but finally when we freeze our work and complete our conclusion, there is nothing wrong in fine tuning the title and the subtitle. So tatha kritva he has made it. So eka eva yuktihi asya aham vivaranam krita. So the classical research methodology you can find. So idanintana thesis madhyepi bhavantaha research methodology iti page bhavati athava section bhavati. What is the methodology that you have followed? Iti bhavati khalu. Tasya idam classical example. So what are all the tools that I have used? What is the definition of it? And then where in my thesis I have used this. Iti asya sampurna vivaranam atra asmabhi drashtum shakyate. This should be a protocol. See, just like research methodology page is a protocol in the theses that are submitted to the universities, Purvatana Kale, this was a protocol. Kautilya Arthashastre Ante Asti Tantrayukti Adhyayah. Charaka Samhitayam, Sushruta Samhitayam cha Ante Tantrayukti Adhyayah Asti. Tamil Bhashayam api, Prachina Tamil Bhashayam api, Tantrayuktinam Upayogah Asti, Grantasya Arambhe. Tantrayuktinam. Te Pratignyaya Pravartante. Karyam Samabhya Atra Upasamhara Samaye Samskrita Grantheshu Upalabhyate. Tamil Grantheshu Tavad Tantrayuktihi Pratignya Sandarbhe Etaha Yuktayaha Upayujyante Asmavihi iti Tolkapiyam Nannul ityadishu Grantheshu Tatha Upalabhyate. So this is the classical way. So Maya Kutaha Arabdham iti cheta. It's not that Tantrayukti existed. Tantrayukti was also applied and used. So yada, when we see that Tantrayukti was there, Tantrayukti was applied, tari asmabhi king kartavyam? We have to follow suit. Katham iti kartavyata api tatra darshita bhavati. Yuktinam upayogah katham karaniyah ityapi atra nidarshanena udaharanena atra pratipaditam vartate. Tasmat saralataya etesham upayogah asmabhihi kartum shakyate. So it was a protocol. Bahushu grantheshu asmabhihi tatra tantrayuktinam upalabdhi asti. Prachina grantheshu drishyate tantrayuktihi iti uktam. So dvatrimshat tantrayuktayaha iti. What are the other associated elements with tantrayuktis? Vayam yada pashyamaha. 32 tantrayuktis in Kautilya's text. Charaka Sushrutadi Samhita Grantheshu 36 tantrayuktis. Itopi chatasraha yuktayah adhikaha api drishyante. Antata gatva chatvarimshat tantrayuktayah Samskrita Granthebhyah asmabhihi upalabdhum shakyante. Tena samam tantra gunaha api santi. Vishishya tatra Ayurveda Sahitya Tantra Gunaha. What is a good treatise? What is the ideal
or what are the virtues of a treatise. Sahapi tatra sumahadyashasvi jira purusha sevitam arthabahulam supranita sutra bhashya kramam ityevam o etat sarvam asti cheta samichinah grantha iti यथा तंत्र गुणाः सन्ति तंत्र दोषाः अपि सन्ति तर्हि व्याहतं कष्ट शब्दम. So most jargons are used, archaic terminologies are used. तत् उपयोगाय भवति वा पठितॄणां न भवति. अतः पदप्रयोग केवलं वैदुष्य प्रदर्शनेन अलं वा ग्रन्थे न. ग्रन्थरचनस्य किं प्रयोजनम् अन्यैः अधीत्य अवगन्तव्यम्. तथा भाषाया प्रयोगः. तर्हि तत्र के दोषाः भवन्ति इति आवलिः एव कृता वर्तते. तस्य पालनमेव कर्तव्यं तावदेव. ओ एते दोषाः. When you finish your thesis, you should use these tantra yuktis. I have in my upcoming publication, I have reworked them into do's and don'ts. यथा माता भोजनं सज्जीकरोति परन्तु तस्य शिशोः मुखे प्रवेशनं करणीयं खलु. तर्हि नानाक्रमेण अस्माभिः तस्य विवेचनं कर्तुं शक्यते. शास्त्रे यथा प्रतिपादितं तथैव अपि अध्येतुं शक्यते. I have also made it into do's and don'ts for a thesis on tantra, based on tantra gunas and tantra doshas. Tantra yukti adharena api maya parameters rachitam asti on content, on structure and language. So tadadharena how I self-evaluate my thesis. See, everyone before submitting the thesis should evaluate one's own thesis. See, yada we self-evaluate it based on these parameters, then there itself a lot of redundancy, lot of mistakes are avoided. And then when I submit it, we will be confident. No need for any compromise on the quality of the thesis. Nowadays, this is the era of self-attestation, right? Earlier, you have to go to a notary public, get the sign and seal, etc., and then make the copy of certificates. Now, you have to self-attest upon your honesty. So, for that, for self-evaluation of your thesis, these methods can be used. I have developed a set of parameters based on that. In the next session, I will show that to you. So, I will just make this last point before we close for lunch. That is, these Tantra Yuktis, I just mentioned a few treatises, Kautilya Arthashastra and Charaka Sushruta Samhita, but about 1700 years of textual utilization of the treatises are there, cutting across various disciplines. See, it is not that you all belong to the same discipline. Some people may be in Darshana Shastra, some may be in Ayurveda Shastra, some may be in Sahitya. You may belong to different disciplines. Some may be in Vyakarana. Texts of different disciplines have utilized Tantra Yukti. Sarvatrikata, Sarvakshetra Gatata Asti Tantra Yukti Nam. Kautilya Arthashastra is the primary text, oldest text which has evidence of the utilization of Tantra Yukti. Then Nyaya Sutra Bhashyepi Kasanchana Anumatam Ityadi Yuktinam. Tatra traces are there. Yukti Deepika iti Sankhya Karikayaha Kachid Vyakhya. Tatrapi Dwadasha Tantra Yuktinam. Tatra Tantra Sampat iti Namna Tasya Ullekha Asti. Tantra Sampadam Etadasti. Ayurveda Shastre Tavat Brihatrayi iti Yaduchyate. Tatra Sarvatrapi Tantra Yuktinam Upayogaha. Punah Purana Granthe Tannama Vishnu Dharmottara Purane Tantra Yuktinam Upalabdhi Asti. Punah independent works on Tantra Yukti api asti. Tantra Yukti Vicharaha Tantra Yuktihi iti Grantaha Upalabdhyate. Tantra Shastrasya Grantheshu api Tantra Yuktihi Vartate. Ishvara Pratyabhijna Vivarti Vimarshini Swachhanda Tantram Vamakeshwari Mata Vivaranam Ityadishu Vyakhya Grantheshu api. Tarihi Tantra Shastram va bhavatu, Puranam va bhavatu, Ayurvedaha, Darshana Shastram, Artha Shastram, Tatra V.S. Agrawalaha iti kaschana, Paniniya Ashtadhyayaha Vishaye, the Contemporary Society of Panini iti ekam pustakam rachayamasa.
तत्रापि कथं तन्त्रयुक्तयः सन्ति पाणिनीय अष्टाध्याय्यां तन्त्रयुक्तयः कति तन्त्रयुक्तयः सन्ति 14 तन्त्रयुक्तयः द्रष्टुं शक्यन्ते इति सः वदति अतः नानाशास्त्रेषु सो मल्टीडिसिप्लिनरी एप्लिकेशन अस्ति अस्य because it speaks about a systematic text construction and presentation. So hence it is applicable, universal in its application. And yatha tarhi कयाचित् भाषयान् तत्र परिमिता अस्ति वा भाषा परिमितिः अस्ति वा इति चेत् वयं तदपि पश्यामः प्राचीन तमिळ् ग्रन्थेष्वपि संस्कृते तावत् 1700 years of reference दृश्यते तमिळ् भाषायां पश्यामः चेत् 1900 years of textual references तोल्काप्पियम् इत्यतः आरभ्य स्वामिनाथम् इति ग्रन्थपर्यन्तं बहुषु तमिळ् व्याकरण अलंकार शास्त्र छन्दशास्त्र ग्रन्थेषु तमिळ् भाषायाम् एतेषां एतासां तन्त्रयुक्तीनाम् उपलब्धिः अस्ति न केवलं तमिळ् तत्रापि तन्त्रगुणाः तन्त्रदोषाः अपि तमिळ् सम्प्रदाये सन्ति न केवलं तमिळ् पाली ग्रन्थेष्वपि ए.के. वार्ड्नर् इत्यस्ति सः इण्डियन् बुद्धिसम् इति एकं पुस्तकं रचितवान् शोध ग्रन्थं रचितवान् तत्रापि नेति प्रकरण पेटकोपदेश इत्यस्ति तस्य सर्वस्यापि तन्त्रयुक्ति प्रभावितता अस्ति इति सः उल्लिखति तस्मात् कारणात् भारतस्य यत् प्राचीन भाषात्रयं यत्र अत्यन्तं विशाला साहित्य सम्पत् अस्ति नाम तमिळ् संस्कृतं पाली बौद्ध ग्रन्थाः सर्वेपि पाली भाषायां भवन्ति अनन्तरं प्राचीन तमिळ् ग्रन्थाः सन्ति पुनः प्राचीन संस्कृत ग्रन्थाः इत्येवं कटिंग अक्रॉस linguistic divide you find the application of the same doctrine that is tantra yukti methodological so this also translingual iti vaktum shaknumah तथा तस्य प्रसारः अस्माभिः द्रष्टुं शक्यते तस्मात् आभारतमपि अस्य न केवलं कटिंग अक्रॉस लिंग्विस्टिक बैरियर्स आभारतम यथा ईश्वर प्रत्यभिज्ञा विवृति विमर्शिनी अथवा कौटिल्य अर्थशास्त्रम यदि उत्तर भारतस्य तर्हि नीलमेघ भिषजा रचित तंत्रयुक्ति विचार ग्रंथः केरलस्थः तमिळ् ग्रंथेषु विद्यमान तंत्रयुक्तः तु तमिळ्नाडु प्रदेशस्य अतः उत्तर भारतात् आरभ्य दक्षिण भारत पर्यन्तं तर्हि स्पेशियो टेम्पोरल so space time language cutting across all these things we see the application of tantra yuktis so if it was universal in the past if these methodologies were universal in the past then current time also it should be applicable if all the from various disciplines people at various levels they used it why not we in our own discipline whatever our discipline is so in our current times also we need to look into these tantra yuktis and appropriately apply them to refine the content or to create original content to structure our content and also express it in suitable appropriate scientific language so the how of it we will see in the next session so with this I have introduced and gave a broad outline of the potentials and possibilities of tantra yukti thank you very much अतीव शोभनं व्याख्यानं श्रीमतां भावो धन्यवादाः भवता अतिसंभारेण अतिविस्तरेण च तन्त्रयुक्तीनां भवता वर्णनं कृतम् अथ च पूर्वस्मिन् काले तन्त्रयुक्तयः कथम् आसन् एवं च तेषां क उपयोगः आसीत् कस्मिन् विषये तैः व्याख्यानं कृतम् इति भवता अत्र प्रोक्तम् परन्तु तन्त्रयुक्तयः याः सन्ति तेषाम् अद्यत्वे अस्मिन् समये कः उपयोगः अस्ति कास्ति प्रासङ्गिकता इत्यपि परिभाषणीयम् यथा भवता प्रोक्तं यत् पूर्वस्मिन् काले राजा आसीत् सः भूमेः आहरणं करोति स्म अथ च तस्य पालनमपि करोति स्म अद्यत्वे अस्मिन् युगे न कोऽपि
कस्याचित् भूमेः आहरणं करोति अपि तु पालनमेव न ददाति। नास्ति कश्चन अस्मिन् समये कानून् भवति, विधि भवति, येन कोऽपि कोऽपि शासकः कस्यापि भूमेः आहरणं कुर्यात्। एवं आहरणम् इति अस्मिन् युगे नास्ति प्रासंगिकम्। एवं च अर्थशास्त्रे तन्त्रयुक्तेषु च ये विधयः अस्मिन् युगे प्रासंगिकाः सन्ति तेषां कथं तुलना स्यात्। ये विधयः पूर्वस्मिन् युगे आसन् तेषां प्रासंगिकता अस्मिन् युगे कथं भवति। राजतन्त्रे शासन कर्मणि अथ च अर्थशास्त्रे तेषां विधीनां प्रासंगिकता समं व्याख्यानं कथं स्यात् इत्यपि वचनीयम् अत्यावश्यकम्। भवद्भिः प्रोक्तं यत् तन्त्रयुक्तेषु पाणिनीसूत्राणां 14 विधीनाम् अपि उपयोगः अस्ति वा, वयं ज्ञातुमिच्छामः। कृपापूर्वकं वदतु यत् 14 विधीनां कः उपयोगः अस्ति, वयम् अनुगृह्णीमः भवन्तम्। धन्यवादः।